विश्वविधानमतल्ला दुर्गतिदारुणकृते तुषितभल्ला नवदानवमला विदधातु जनान सुभान अल्लाह। साधकों के लिए, सर्वसामान्य व्यक्तियों के लिए बड़ी से बड़ी आपत्तियों में संकट से छुटकारा पाने के लिए शास्त्रों में भगवती के 32 नाम कहे गए हैं। इन 32 नामों का प्रतिदिन यदि 108 बार पाठ किया जावे और विधिवत गुरुमुख से सीखकर हवन अर्चन आदि की प्रक्रिया अपनाई जावे तो ऐसा कोई भी दुख नहीं है जिससे व्यक्ति छुटकारा नहीं पा सकता है। मैं उन नामों के लिए उच्चारण की प्रक्रिया आप लोगों को समझा रहा हूँ। दुर्गा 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 दुर्गार्ति समनी दुर्गार्ति समनी दुर्गार्ति समनी दुर्गा पद विनिवारिणी दुर्गा पद विनिवारिणी दुर्गा पद विनिवारिणी दुर्गमच्छेदिनी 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 दुर्गसाधिनी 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 दुर्गनाशिनी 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 दुर्गतोद्धारिणी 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 दुर्गनिहंत्री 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 दुर्गमापहा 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 दुर्गमज्ञानदा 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 दुर्गदैत्यलोकदवानला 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 दुर्गमा दुर्गमा दुर्गमालोका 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 दुर्गमात्मस्वरूपिणी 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 दुर्गमार्गप्रदा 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 दुर्गमविद्या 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 दुर्गमाश्रिता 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 दुर्गमज्ञान संस्थाना दुर्गमज्ञान संस्थाना दुर्गमज्ञान संस्थाना दुर्गमध्यानभासिनी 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 दुर्गमोहा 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 दुर्गमगा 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 दुर्गमार्थ स्वरूपिणी दुर्गमार्थ स्वरूपिणी दुर्गमार्थ स्वरूपिणी दुर्गमासुर संहंत्री दुर्गमासुर संहंत्री दुर्गमासुर संहंत्री दुर्गमायुधधारिणी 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 दुर्गमांगी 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 दुर्गमता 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 दुर्गम्या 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 दुर्गमेश्वरी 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 दुर्गभीमा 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 दुर्गभामा दुर्गभामा दुर्गभा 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 दुर्गदारिणी दुर्गदारिणी। दुर्गदारिणी नामावलिमिमां यस्तु दुर्गाया मम मानवः पठेत् सर्वभयान्मुक्तो भविष्यति न संशयः। नामावलिमिमां यस्तु दुर्गाया मम मानवः पठेत् सर्वभयान्मुक्तो भविष्यति न संशयः। क्रीं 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 विश्वविधानमतल्ला दुर्गति दारुण कृते तुषित भल्ला हत नव दानव मल्ला विदधातु जनान सुभान अल्ला। क्रीं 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 दुर्गा दुर्गातिशमनी दुर्गा पदविनिवारिणी दुर्गमच्छेदिनी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोद्धारिणी दुर्गनिहंत्री दुर्गमापहा दुर्गमज्ञानदा दुर्गदैत्यलोकदवानला दुर्गमा दुर्गमालोका दुर्गमात्मस्वरूपिणी दुर्गमार्गप्रदा दुर्गमविद्या दुर्गमातृदा दुर्गमज्ञानसंस्थाना दुर्गमध्यानभासिनी दुर्गमोहा दुर्गमगा दुर्गमार्थस्वरूपिणी दुर्गमासुरसंहन्त्री दुर्गमायुधधारिणी दुर्गमांगी दुर्गमता दुर्गम्या दुर्गमेश्वरी दुर्गभीमा दुर्गभामा दुर्गभा दुर्गदारिणी नामावलिमिमां यस्तु दुर्गाया मम मानवः पठेत् सर्वभयान्मुक्तो भविष्यति न संशयः। ये दुर्गा के 32 नाम हैं। यदि इनको चतुर्थ्यंत करके और फिर शुद्ध धुले हुए सफ़ेद तिल मंगाए जाएं, उनमें शहद मिलाया जाए और मिलाकर इसका हवन किया जाए, कम से कम 100 पाठों का हवन किया जाए, तो निश्चित ही बड़ी से बड़ी आपत्तियां, विघ्न बाधाएं दूर होती हैं। अथवा घर में गेहूं के आटा को लेकर उसमें गुड़ मिलाकर शुद्ध गाय के घी में पुआ बनाए जाएं, आंवले के बराबर, उन पुआओं से हवन किया जाए तो भी सारी बाधाएं दूर होती हैं। अथवा दैनिक पुष्प ले लिए जाएं, किसी के भी पुष्प हों, यदि लाल कनेर के हैं तो बहुत अच्छा, पीत कनेर है तो भी अच्छा, अन्यान्य सुगंधित पुष्पों को लेकर, बिल्व पत्र आदि को लेकर, यदि कुछ नहीं है तो चावल में हल्दी मिलाकर उन्हें लेकर इन नामों से चतुर्थ्यंत करके यदि भगवती का अर्चन किया जाता है तो भी सारी बाधाएं दूर होती हैं, ये निश्चित है। और ये सभी को करना चाहिए, वो स्त्री हो पुरुष हो, ब्राह्मण हो क्षत्रिय हो, वैश्य हो शूद्र हो, पौरस्त्य हो, शंकर हो, कोई भी हो, सभी के लिए विहित है। वृंदावन बिहारी लाल की जय।